Hi, यदक्तिरेशसंपर्का परमानंद संभव तस्में ते चरणाजा पाज्यम शुद्धा कल्पये लिंगरोपणे श्री सांबा नम पाद्यम समर्पया मे मौलन शुद्धोदे नापयापत्रय हरम दिव्यं परमानंद लक्षण तापत्रय धर्म के तवाघ्यं कल्पयाम्य हम लिंगरोपणे श्री सांबा नम अर्घ्यमर्घ्यम समर्पया मे मौलन शुद्धोदे नापया मे वेदा नाम மே आचम कलपयाम चाह शित में लिंग रोपणे श्री सांबा यम मुखा मुखे आचमनीय सामर्पया मोलन शुद्धोदेन स्थयामे सर्वस्थ हेना मधुपर्क महारे कल्पया प्रसीद मे लिंग रोपणे श्री सांबा यम मधुपर्केण स्नापयानंद मद्दी जमोत सांगोपांग मिद स्न कलपयाम प्रसाद मे लिंगणे I should do the gayness by I mean. um. ఆప్యాయ స్వ సమే విశ్వ ది భవాచ సంగతే లింగ రోపణే శ్రీ సాంబాయ నమ క్షీరే స్నాపయా ఈశాన మంత్రేణ శిధోదేణ స్నాపయా అతిశరస్ వచ్చిన సురీన ముఖాచరత్ ఆంజిషింగణే శ్రీ సాంబాయ నమ దా पुरुषमन्त्रेण चिदोदकेन स्थापयामि ओ शमसे जातिरसे ते जाते देव वसवितात्मरा स्वच्छिद्रेण पवित्रेण वसा लिङ्गणे से साम्बाय नमः कृतेन स्थापयामि अघोरमन्त्रेण चिदोदकेन स्थापयामि ओ मधुवता रतायते मध सिन्धवः माधेन सन्तोषदे मधुनर्तमुदोषसे मधु मत्पार्थिवं रजः मधुद्रौरस्त्व न पिताः मधुमानो वनस्पतिर्मधुमामस्त्वः माधुर्गा वा न्तु नः लिङ्गरोपिणे श्री नमः मधुरः स्थापयामि वामदेव मन्त्रेण श्रद्धोदकेन स्थापयामि ॐ स्वागवस्व दिव्याय जन्मने स्वादरिन्द्राय सुहवे गुणान्ने स्वादर्मित्राय वरुणाय वायवे बृहस्पतये मधुमाला आभ्यः लिङ्गरोपणे श्री साम्बाय नमः शर्करया स्थापयामि जातमन्त्रेण शुद्धोदकेन स्थापयामि ओ प्रकाव्यमुशने व्रवाणो देवो देवानाम् जनिमा विभक्तिः महे रदश चिबन्धः पावताः पादावराहो अभ्येति रेभन्नः श्री साम्बाय नमः कदळे फलरसेन स्थापयामि मूलेन शुद्धोदकेन स्थापयामि वा श्विने पवमानादिव दिव्या अस्र ग्रन्पयस धरे मणे प्रान्तर्षयास्ताविरे रसृक्षता ये त्वा मृजन्तु शेषा न वेदशाः लिङ्गरोपणे श्रीसाम्वाय नमः द्राचारसेन स्थापयामे वरेण शब्दोदकेन स्थापयामि ॐ आक्रान् समद्र प्रथमे विधर्मन् जनयन् प्रजा भुवनश्च राजा प्रशा पवित्रे अधिशा No, I'm away. ब्रह सोमावारदेशवानयन्दो लिङ्गरोपिणे श्रीसाम्बाय नमः कपित्तरसेन स्थापयामि मौलेन शुद्धोदकेन स्थापयामि ओ अस्वच्छता प्रवाजिन गव्या सोमा साहश्वया शत्र सावीरया शवाः लिङ्गरोपिणे श्री नमः कर्जोरसेन स्थापयामि मौलेन शुद्धोदकेन स्थापयामि one um. पत्रम वतम यजामहे सगंधम पस्ते वर्धनम वोर्वारकमे वंदनान वृत्तार्मक्षे अमृता आतो लिंगरो बने श्रेष्ठमाय नमः वोर्वारकरसे नस्तापयामे मोरे नशुद्धो जगे वाम प्रजापतिर्वा ताने पक्षमाने यजस्वाला इच्छविते रते यजस्वाला प्रत्तारा भवते रते लिंगरो बने साम्वाय नमः ईशर रसेन स्थापयामे मौलेन शुद्धोदकेन स्थापयामि ओम् आदमसन्तलिल मे वस प्रजापतिरेकः पुष्कर भरणे समभवत् तस्यान्तरमनसिकामः समवर्तत यजगन्त्रेयमिते लिङ्गरोपणे श्रीसाम्बाय नमः नारिकेण रसेन स्थापयामि मौलेन शुद्धोदकेन स्थापयामि पवित्रम् ते वितदम् ब्रह्मणस्पदे प्रबरजात्रा परे चे विश्वतः अधप्तनो रत धामाश्रदे कृ हन्तः समाशद नमः आम्लोदकेन स्थापयामि मूलेन च स्थापयामि व

दिव्य पक् पंधा धारायापयाहा परमेश अलंकरण अक्षतान सामर्पयामे त्रिजन त्रिगुण आकार जन्म पाप संहारमे एक शिवापण वनस्पतिपेट दूप वा अग्रह सर्वे नम धोपोय प्रतिरक्षता धोपम आघ्रापयाम देशं नैवेद्यं दे� நைவேரம்யம் தாம்பரம் பிரதிலட்சத தாம்பாஜம் கர கபஸ் அனந்த புண்ணம் பிரயாமி மஹேஸ்வர பிரதட்சிணம் சமர் பாத்தம் மதோ ஆனம் பதவிய தானே அப்படின் यजमानाय ते ददाते कर्पोरदेवं दर्शयामे घण्टानादं द्रावयामे मन्त्राकृतां समर्पयामे नमस्कारं करोमि ॐ महेश्वराय नमः ॐ शम्भवे नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः ॐ गवर्धिने नमः ॐ नीललोहिताय नमः ॐ शकराय नमः ॐ शूलपाणये नमः ॐ खवाङ्गिने नमः ॐ विष्णुवल्लभाय नमः ॐ शिपिविष्टाय नमः ॐ अम्बिकानाथाय नमः ॐ श्रीकण्ठाय नमः ॐ भक्तवत्सलाय नमः ॐ भवाय नमः ॐ शर्वाय नमः ॐ त्रिलोकेशाय नमः ॐ शिकण्ठाय नमः ॐ शिवाप्रियाय नमः ॐ उग्राय नमः ॐ कपालिने नमः ॐ कामारये नमः ॐ अन्धकासुरसूदनाय नमः ॐ गङ्गाधराय नमः ॐ ललाटाक्षाय नमः ॐ कालकालाय नमः ॐ कृपानिधये नमः ॐ भीमाय नमः ॐ परशुहस्ताय नमः ॐ मृगपाणये नमः ॐ जटाधराय नमः ॐ कैलासवासिने नमः ॐ कवचिने नमः ॐ कठोराय नमः ॐ त्रिपुरान्तकाय नमः ॐ वृषाङ्काय नमः ॐ वृषभारूढाय नमः ं भस्मोद्भूडितविग्रहाय नमः ॐ सामप्रियाय नमः ॐ स्वरमयाय नमः ॐ त्रयीमूर्तये नमः ॐ अनीश्वराय नमः ॐ सर्वज्ञाय नमः ॐ परमात्मने नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ हविषे नमः ॐ यज्ञमयाय नमः ॐ सोमाय नमः ॐ पञ्चवक्त्राय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनाथाय नमः ॐ प्रजापतये नमः ॐ हिरण्यरेतसे नमः ॐ दुर्धर्षाय नमः ॐ गिरीशाय नमः ॐ गिय नमः ॐ अनधाय नमः ॐ भुजङ्गभूषणाय नमः ॐ भर्गाय नमः ॐ िरिधन्वने नमः ॐ गिरिप्रियाय नमः ॐ कृत्तिवाससे नमः ॐ पुरारातये नमः ॐ भगवते नमः ॐ प्रमथाधिपाय नमः ॐ मृत्युञ्जयाय नमः ॐ सूक्ष्मतनवे नमः ॐ जगद्व्यापिने नमः ॐ जगत्पुरवे नमः ॐ व्योमकेशाय नमः ॐ महासेनजनकाय नमः ॐ चारुविक्रमाय नमः ॐ रुद्राय नमः ॐ भूतपतये नमः ॐ स्थाणवे नमः ॐ अहिर्बुध्न्याय नमः ॐ दिगम्बराय नमः ॐ अष्टमूर्तये नमः ॐ अयेकात्मने नमः ॐ सात्विकाय नमः ॐ शुद्धविग्रहाय नमः ॐ शाश्वताय नमः ॐ खण्डपरशवे नमः ॐ अजाय नमः ॐ पाशविमोचकाय नमः ॐ मृडाय नमः ॐ पशुपतये नमः ॐ देवाय नमः ॐ महादेवाय नमः ॐ अव्ययाय नमः ॐ हरये नमः ॐ पूषदन्तभिरे नमः ॐ अव्यग्राय नमः ॐ दक्षाध्वरहराय नमः ॐ हराय नमः गनेत्रभिरे नमः ओम् अव्यक्ताय नमः ॐ सहस्राक्षाय नमः ॐ सहस्रपदे नमः ॐ अपवर्गप्रदाय नमः ॐ अनन्ताय नमः ॐ तारकाय नमः ॐ परमेश्वराय नमः इति श्री अष्टोत्तरशतनामा वणिः

你会怎样？